अत्र उपस्थितेभ्यः यजुर्वेदीयेभ्यः अन्येभ्यः संस्कृतप्राचार्येभ्यः महीयां नमो वाक्यान् निवेद्य इदानीं कञ्चन विषयमधिकृत्य कस्यच शीर्षकं शङ्कराचङ्करभाष्यविमर्शः तं ग्रन्थमाधारीकृत्य किञ्चित् वक्तुमभिलषामि। शङ्करो इति शङ्करः इति व्युत्पत्तिः ज्ञायते खलु शङ्करोति। अत्र भाष्यपदस्य विशेषणत्वेन शङ्करपदम्, तस्य विशेषणत्वेन च अशङ्करपदम् इति अस्मात् शीर्षकात् ज्ञायते। विमर्शः विवेचना विषयबोधे तादृ शङ्करं यद् भाष्यम् अशङ्करं च यद् भाष्यं तयोर्विवेकः विमर्शः मया क्रियते। हिन्दी हिन्दी शीर्षकादिदमवगम्यते यत् ग्रन्थकर्तुः एकं भाष्यं शङ्करम् अपरच्च अशङ्करम्। किं भाष्यं शङ्करं भाष्यम् अशङ्कर शङ्करं न करोति शङ्करम् एतत् न भवति इति। किं भाष्यं शङ्करं भाष्यं शङ्करेण विरचितं भाष्यं शङ्करभाष्यं शाङ्करभाष्यमिति इत्यपि भवति शङ्करम् इति भवति शङ्करम् इदं भाष्यं शङ्करेण विरचितं शाङ्करम् इत्येव तथा च शङ्करभाष्यं शङ्करेण रचितम् तत्र अशङ्करेण रचितं च अशङ्करं भाष्यम् इति एतेषाम् अभिप्रायः। तत्र सूचितः ग्रन्थकर्त्रा एवं वर्तते अग्रे गच्छति अयञ्च ग्रन्थः रचितः वेल्लङ्कोण्डरामराय सुप्रसिद्धः कविः आसीत् प्रायः शतवर्षेभ्यः प्राक् आसीत्। मया आदौ कश्चन उपोद्घातः दीयते तस्य कवेः उपरि, तदनन्तरम् एकः विचारः प्रवर्तते कविना। वस्तुतः कविः इति सुप्रसिद्धः यतः अनेन काव्यान्यपि रचितानि, परन्तु शास्त्रवेत्ता अपि महामेधावी अपि च, यथा तत्र बहवः ये प्रतिभावन्तः अल्पीये एव वयसि स्वीयं प्राणं परित्यजन्ति तद्वद् अयमपि ऊनचत्वारिंशत् वयस्कः एव दिवङ्गतः। अत्रान्तरे बहूनि काव्यानि रचितवान् अथ च विमर्शात्मकाः ग्रन्थाः अपि तेन रचिताः इति ज्ञायते। तत्र विचारः क्रियते एस् पि आर् बि इत्युक्तौ शङ्करभाष्यं तत्र कः ग्रन्थः प्रामाणिकः इति आदौ अनेन विचारः प्रवर्तते। प्रामाणिको नाम कः? प्रामाणिकः प्रामाणिक तद्विचारयामः। तत्र अद्वैतिनां मते तावत् शङ्करेण यत् रचितं भाष्यं तदेव प्रामाणिकम् इति ते कथयन्ति, ते च प्रामाणिकं भाष्यं प्रामाणिकम् इति कथयन्ति। केचन मध्यस्थाः ये भवन्ति ते कथयन्ति अत्र केचन अंशाः विद्यन्ते तत्र केचन अंशाः विद्यन्ते, ये अंशाः ग्राह्याः अस्मात् ते अंशाः ग्राह्याः अन्यस्माच्च अन्ये अंशाः ग्राह्याः अत्र अनुक्ताः ये विशेषाः वर्तन्ते ते तस्मात् ग्राह्याः इति
उभयोपि प्रामाणिकमिति वक्तुं पार्यते इति मध्यस्थः अभिप्रयति अन्ये नवनागरिकाः इति कथयन्ति नवनागरिकाः कथयन्ति अनेन किं प्रयोजनं तेन वा किं प्रयोजनं वयं तु विचारयामः शरति मार्गं मध्ये किं भवति तेनैव लाभो भवति एतेषां ग्रन्थानां विचारणेन को वा लाभः अतः उभयम् अग्राह्यम् इति चतुर्थः पक्षः भवितुम् अर्हति शङ्करभाष्यं ग्राह्यं रामानुजभाष्यं ग्राह्यम् उभयमपि ग्राह्यम् अनुभयं ग्राह्यम् इति चत्वारः पक्षाः भवितुम् अर्हन्ति तत्र एते किं कुर्वन्ति आदौ पक्षचतुष्टयम् उपस्थाप्य तदनु तत्र ये ये पक्षाः निराकरणीयाः तान् निराकृत्य अन्ततो गत्वा शङ्करभाष्यमेव ग्राह्यम् इति स्वीयमभिप्रायं व्यवस्थापयति तत्र केन हेतुना इदं ग्राह्यम् इत्युक्तौ अस्यैव प्रामाणिकत्वात् इदं ग्राह्यम् तथा च प्रामाणिकम् एतदेव न तु अन्यत् इत्यत्र किं प्रयोजकम् इति अस्माभिः वक्तव्यम् प्रामाणिकत्वप्रयोजकं किम् इति विचार्य तच्च प्रयोजकम् अत्रैव उपलभ्यते इति कृत्वा एतदेव ग्राह्यम् इति स्वीयम् उपस्थापयन्ति उपोत्थापरूपेण तदनन्तरं तत्र ग्रन्थे प्रविश्य एतैः यः अभिप्रायः आविष्कृतः तैश्च यः अभिप्रायः आविष्कृतः अनयोः तुलनां कृत्वा एतदेव युक्तियुक्तं भवति इति बहुत्र इदानीं व्यवस्थापयन्ति अस्मिन् ग्रन्थे इति प्रकारः ग्रन्थप्रकारः अनन्तरम् अहम् असशब्दार्थः कः इति यथा तत्र विवेचना कृता तदपि प्रायः अस्मिन् सन्दर्भे न भवति अग्रिमे पार्श्वे वा भविष्यति एते कथयन्ति प्रायः चत्वारिंशदधिक-100 ग्रन्थाः अनेन रचिताः अल्पः कश्चन ग्रन्थः भवति कश्चन महांशः भवति एवं रूपेण एते आन्ध्रदेशीयाः गुण्टूर् प्रान्ते बेल्लकोट्टरामरायनामकः स्वामीजी आल्सो लिव्ड् फार् 39 इयर्स् प्रायः समकाले एव 1914 ओ 14 तदानीं अनन्तरं पित्रो नाम मोहनराव मन्वाम्बा इति भरद्वाजगुरुकुलोत्पन्नः विष्णुभक्तः आसीत् इत्यपि ज्ञायते तत्र राव इति निर्दिष्टत्वात् प्रायः द्वैती स्यात् इति भावये न जानीयः एवं वर्तते अथवा तत्र अन्येपि भवन्ति नियोगे प्रावे नियोगे तत्र उपनिषत् ब्रह्मयोगे कथयामि तत्र आन्ध्रदेशे एव व्यवहारः वर्तते ये वस्तुतः प्रतिग्रहेण विना स्वीयं जीवनं यापयन्ति ते न नियोगिनः ये तु अन्यत्र गत्वा नियुक्ताः भवन्ति अहं वृणे इत्यत्र नियोगः भवति ते नियोगिब्राह्मणाः इति तत्र अनियोगिब्राह्मणापेक्षया नियोगिब्राह्मणाः किञ्चित् अपकृष्टाः इति तत्र वर्तते व्यवहारः स्वीयं जीवनं तावत् प्रतिग्रहेण तेषाम् अभवत् भवतु तत्र कदाचित् तत्र तस्य हयग्रीवस्य स्वप्ने आविर्भावः आसीत् तन्मन्त्रोपदेशश्च आसीत् तदनु तस्य प्रतिभा महती जाता तदनन्तरम् अनेके ग्रन्थाः विरचिताः इति तस्य चरित्रस्य निर्वचनम् एकं कृतं वर्तते अथ च अत्र एतेषां विशेषः अखिलशास्त्रवेत्ता वेदान्तबुद्धगर्भेः
एतद्वा तद्वा उभयं वा इति पक्षचतुष्टयमेव भवितुम् अर्हति।
पक्षचतुष्टये उपस्थाप्य अनन्तरं क्रमशः खण्डनं कार्यम् अथ च एतत् पदं बुभुत्सुभिर् मुमुक्षुभिः इति यत् पदं प्रयुक्तं वर्तते तत् स्वारस्यभरितम् मुमुक्षुभिः उपादेयम् इति उक्तं बुभुत्सुभिः उपादेयम् इति बुभुत्सा नाम भोक्तुमिच्छा मुमुक्षा भोक्तुमिच्छा तत्र संसारात् ये मुमुक्षवः तैः अस्य ग्रन्थस्य उपादानम् अवश्यं कार्यम् इत्यपि वक्तुं न शक्यते केचन मार्गान्तरेणापि मोक्तुं शक्नुवन्ति ग्रन्थस्य अध्ययनात् परिशीलनादेव मोक्षः इति वक्तुं न शक्यते यतोहि कर्मणैव संसिद्धिम् आश्रितादयः अन्येन मार्गाः विद्यन्ते प्रयुज्येत तर्हि अन्यतरस्य उपादेयत्वं न याति बुभुत्सुभिः इति उच्यते चेत् बुभुत्सा मम तु बहुषु विषयेषु भवितुमर्हति मुमुक्षाभावे बुभुक्षा भवितुमर्हति बुभुत्सा भवितुमर्हति बुभुत्साभावेपि मुमुक्षवः बहवः वर्तन्ते बुभुत्सा इत्युक्तौ अस्य ग्रन्थस्य कुत्र वा तात्पर्यम् इति अवगमनम् तथा च बुभुत्सा मुमुक्षा यस्य वर्तते तेन अवश्यं अवश्यम् उपादेयं कश्चन ग्रन्थविशेषः इति प्रतिपादयितुम् आदौ तत्र विशेषणद्वयं तैः उक्तं वर्तते इति भाति तत्र शङ्करशङ्करस्साक्षात् इति वचनात् शङ्करावतारशङ्करभुष्यमेव उपादेयम् इति अद्वैति कुतः कथयन्ति शङ्करशङ्करस्साक्षात् साक्षात् परमेश्वरस्य अवतारभूताः शङ्करभगवत्पादाः अतः तैः यः प्रतिपादितः अर्थः स एव श्रेयान् भवितुमर्हति इति कृत्वा तदेव उपादेयम् इति एते कथयन्ति ते च कथयन्ति तत्र सदीयात् रामानुमुनिवरात्मा खणिपतिः इति स्मृतिवचनं वर्तते तत् रामानुमुनिः खणिपतिः खणिपतिर्नाम आदिशेषः आदिशेषस्य अवतारभूतः आदिशेषस्य अवतारः तथा च ईश्वरांशः तत्रापि वर्तते इति कृत्वा एतद्वचनम् उपादेयम् इति एते कथयन्ति अन्ये च एकत्र अविद्यमानानां विषयाणां उभयमुपादेयम् इति मध्यस्थाः परस्परविरोधेन उभयम् उपादेयम् इति नवनागरिकाश्च कथयन्ति इति पक्षचतुष्टये नवनागरिका के नवनागरिकः तस्मिन् ग्रन्थे एव वर्तते तस्मिन् समये नवनागरिकमेव नवनागरिक श्रीरामकृष्णेन उक्तम् इदानीं ब्रह्मज्ञानिन इति अबौट् ब्रह्म समाधि सेस् इदानीं ब्रह्मज्ञानी तत्र इदानीं किं क्रियते चेत् नवनागरिकपक्षः आदौ कृते खण्डितः बुभुत्सुभिः मुमुक्षुभिः तत्र ये नवनागरिकाः आदित्य विराजमानाः वर्तन्ते तेषां उभयम् अनुपादेयम् इति कृत्वा यथाः उभयम् नोपादेयम् इत्युक्तौ लौकिकव्यवहारेण वयं गच्छामः इत्यभिप्रायः अथापि अहं मोक्तुमिच्छां वर्तते चेत् यत् न भवितुमर्हति इति शरीरपोषणार्थी सन् आत्मानं निरीक्षते
ग्राहं गारुधिया कृत्वा नदीं कर्तुं सैत्स्यति इति तद्वत् तत्र शरीरपोषणार्थी शरीरपोषणार्थी इत्युक्तौ रौद्रहायः व्यवहारः येन च अस्माकं संरक्षणं भवितुमर्हति धनार्जनादिकं एतस्मिन्नेव अहं रतो भवामि इति यः इच्छेत् तस्य कदाचिदपि मोक्षो न भवितुम् अर्हति इत्यत्र दृष्टान्तः दीयते ग्राहं दारुधिया कृत्वा ग्राहो नाम नदी कर्तुं सहिष्यति सो नदी को पार करने सोचा तो इसको पकड़ा कैसा हो सकता है वो जहां जाएगा वहीं जाएगा तो ग्राहं दारुधिया कृत्वा नदी कर्तुं सहिष्यति तद्वत् अत्र कथयन्ति आत्मावारे द्रष्टव्ये स्वर्गमेवं ध्यातव्यः इति कुतत्वमिदं तत्र द्रष्टव्ये श्रोतव्यो मन्तव्यो ध्यातव्यः इत्यत्र अत्र कश्चन विचारः इति प्रवर्तते तत्र द्रष्टव्यः इत्युक्ते ज्ञातव्यः इत्यर्थः कथं श्रवणेन मननेन विदिध्यासनेन च किं नाम श्रवणम् इत्यपि एते प्रसङ्गात् सूचयन्ति श्रवणं नाम केवलं तत्र शब्दस्य कर्णवर्ति आकाशप्रवेशः इति न अभिप्रायः केवलम् अवगमः इत्यपि न अभिप्रायः परन्तु तात्पर्यनिर्णयानुपूर्वो व्यापारः इति अस्ति तात्पर्यनिर्णयानुपूर्वो व्यापारः वेदान्तवाक्यानां तात्पर्यनिर्णयानुकूलो व्यापारः श्रवणम् इति तावत्पर्यन्तम् अस्माभिः कर्तव्यं भवतु तत्र तदर्थम् इति श्रवणं नाम वेदान्तानाम् अद्वितीये ब्रह्मणि तात्पर्यनिर्णयानुकूलो व्यापारः न तु श्रवणमात्रम् कुतः एवम् उच्यते इत्युक्तौ यावता एतावानर्थः श्रवणपदार्थस्य न वर्ण्यते तावता तत्र सार्थक्यमेव न स्यात् यतोहि तत्र स्वाध्यायोद्धेतव्यः इत्यनेनैव वेदान्तवाक्यानां श्रवणं तु जातमेव परन्तु तात्पर्यावगतिः यावता अनेन किञ्चित् विचार्यते तावता न भवति किञ्चित् वा विचार्यते अतः तत्र तात्पर्यनिर्णयानुकूलो व्यापारः इत्येतावत्पर्यन्तं गन्तव्यम् पुनर्विधि वैयत्वात् इति कथे यतोहि तत्रैव विधिः वर्तते केवलं श्रवणम् इत्युक्तौ तत्र कर्णहस्तुल्यवच्छिन्न नभसि शब्दानां प्रवेशः एतावन् मात्रं विधि उच्येत तर्हि तत् पूर्वमेव जातम् अतः अस्य विधेः वैयर्थ्यं भवति वैयर्थ्यात् सद्वितीयमेव ब्रह्मा इति वाच्यम् एकमेवाद्वितीय वेदान्तेषु इदमुच्यते अयमात्मा अयमात्मा ब्रह्म इति वाक्यं कुत्र एतत् महावाक्यं न वा तत्त्वमसि इति महावाक्यं खलु तत् कुत्र वर्तते तत्त्वमसि छान्दोके छान्दोके षष्ठे वर्तते खलु अयमात्मा ब्रह्म इति ऐतिरेय भूतं भूतं भविष्यति
सामान्यतः शरीराच्छिन्न पदार्थः अस्माभिः गृह्यते अयमात्मा इत्युक्तौ तत्र शरीराच्छिन्न पदार्थे आत्मबुद्धिः भवति न तु अन्यत्र अन्यत्र तु आत्मबुद्धिः न भवति अयमात्मा इत्युक्तौ शरीराच्छिन्न प्रदेशः अयमात्मशब्देन सामान्यतः गृह्यते अयमात्मशब्दः ब्रह्मशब्देन प्रयोग दृश्य है ब्रह्म तो अपरिच्छिन्नम् अयमात्मा तो परिच्छिन्नः इति अनयोः कथं सामानाधिकरण्य प्रयोग इति संशयः भवति तथा च कदाचिदपि एकात्मत्वं न भवितुम् अर्हति अयमेव तत् इति वाक्यप्रयोगः वर्तते तत् कथञ्चिदपि न भवितुम् अर्हति इति या भावना सा असम्भावना कथञ्चिदपि अयमात्मा अपरिच्छिन्नो न भवति कथञ्चिदपि अयमात्मा नित्यो न भवति कथञ्चिदपि अयमात्मा सर्वज्ञो न भवति इति अपरिच्छिन्नस्य परिच्छिन्नेन कदाचिदपि तुल्यता न भवितुम् अर्हति इति या भावना सा असम्भावना असम्भावनायाः निवृत्तिः मननेन भवति इत्युक्तौ तत्र युक्तिचिन्तने अयमात्मशब्देन न तु शरीरपरिच्छिन्नः पदार्थः गृह्यते इत्यादि युक्तिचिन्तनेन भवति इति मननपदार्थस्य मननपदार्थेन भाव्यमानप्रयोजनम् असम्भावना निवृत्ति इदानीं तत्र असंभावना शास्त्र प्रतिपादिते अर्थे न संभवति इति बुद्धिः तस्य निवारणं मरणपदार्थे शास्त्र प्रतिपादितः यः अर्थः सः न सङ्गच्छते इति आदौ या प्रतीतिः तस्याः प्रतीतेः निराकरणं मरणपदार्थे इति असंभावनायाः निवृत्तिः अनन्तरं विपरीतभावना इदानीं मया मननेन इदं ज्ञायते यत् तत्र असम्भावनया पूर्वं मया अनुभूता सा तु इदानीम् अपास्ता शास्त्रेण यः अर्थः प्रतिपादितः स तु सङ्गच्छते एव परन्तु मम तु अनुभवारूढः न भवति यतोहि विपरीतवासनाः माम् अन्यथा नयन्ति यद्यपि युक्त्या एतत् समीचीनमिति भाति तथापि अनुभवेन अयं विरुद्धः भासते नित्याचिन्त्यमाने अनयोः तुल्यता तु सङ्गच्छते परन्तु अनुभवात् भवति इति तत्र विपरीतभावना तत्तु निधिता तात्पर्यनिर्णयः कर्तव्यः इति आयातु वेदान्तानाम् अद्वितीये ब्रह्मणि समन्वयः इति तात्पर्यनिर्णयः श्रवणः तच्च कर्तव्यम् यावता तत् न क्रियते तावता आत्मज्ञानं न भवितुमर्हति यावता आत्मज्ञानं न भवति तावता शोकनिवृत्तिः न भवति इति कृत्वा शोकनिवृत्तिः येन तु इष्यते तेन श्रवणम् अवश्यं कार्यमेव नवनागरिकपक्षः न तु ग्राह्यः इति सूचयितुम् एतावता यतैः उक्तम् तद् तात्पर्यनिर्णयः प्रकृतमीमांसाशास्त्रप्रकारेव कर्तव्यः प्रकृतमीमांसा इत्युक्तौ शारीरिकमीमांसा तावत् शारीरिकमीमांसायाः कारणेनैव तत्र एतादृश तात्पर्यनिर्णयः भवति तात्पर्यनिर्णयानन्तरम् अनुभवारूढः आयोजकः भवति आचार्य असंभावना अस्त अयमात्मा ब्रह्म ब्रह्म कदापि आत्मा अतः अग्रे
यथा नीलो घटः घटः इति भवत् अत्र काचित् असंभावना नास्ति तथैव अयम् आत्मा ब्रह्म पश्यतु तत्र नीलपदार्थः घटपदार्थस्य भिन्नतया न प्रतीयते अत्र तु तत्र भिन्नतया तत्र विशेषणं तत् एतत् तु न विशेषणम् खलु घटपदार्थः यः तत्र कश्चन विशेषः वर्ण्यते अत्र तु भिन्नतया प्रतीयमानं वस्तुद्वयं स्वीकृत्य एतत् तदभिन्नमेव इति बोध्यते तत्र पदार्थद्वयं न भाति अन्यादेश तरी अनो अभेद खलु अन सूच्य अभेद कथम भवती प्रश्न अयम पदार्थ परिच्छिन्न पदार्थ परिच्छिन्न पदार्थ से अपरिच्छिन्न पदार्थेन कथम प्रयोग परिच्छिन्न तत्र व्याप्यः अर्थः किमिति व्याप्यः एका एव कस्य एव अपरिच्छिन्न तर्हि नीलः घटः व्याप्यः अस्ति घटस्तु व्यापकः अस्ति तर्हि नीलो घटः घटः इति व्यवहारः यथा भवति तर्हि अयम् आत्मा ब्रह्म व्याप्यः व्यापकः इति नीलो घटः एक एव इदानीं पश्यतु तत्र इदानीं व्याप्यव्यापकार्थौ इदानीं तथा न गृह्यते इदानीं यः नीलः इदानीं पदार्थः यः तस्मिन् कश्चन विशेषांशः अत्र बोध्यते तावदेव अत्र तु पृथक् पृथक् तत्र अनयोः तावत् विपरीतगुणः भासते वा अत्र तु विपर्यस्तत्वं भाति इति कृत्वा निर्णयानुकूलो व्यापारः इत्युक्तं खलु उपनिषत्कुसुमग्रथनार्थत्वात् सूत्राणाम् इति तत्र अनेन रूपेण भवति वेदान्तवाक्यकुसुमग्रथनार्थत्वात् सूत्राणाम् इति तत्र शङ्करभाष्यम् अदेव अत्र कथयन्ति वृत्तिकारमतानुयायित्वात् वृत्तिकारस्य प्राचीनत्वात्
ప్రామాణిక భాష్యం వృత్తికార ఇది భాష్యేపి ఏదత్ పూర్వవర్తిన శంకరాచార్యాణం పూర్వవర్తిన కేచన వృత్తికారాః ఇది ఉల్లేఖ క్రియతే తన్మద అనుయాయిత్వాత్ రామానుజ భాష్యస్య వృత్తికారస్య శంకరాపేక్షయా ప్రాచీనత్వాత్ తదేవ భాష్యం గ్రాహ్యం ప్రాచీనత్వం ప్రామాణిక ఇది కృత్వా ఏదే కథే కదా ఏదే కథే పురాణ వృత్తి వల్ల సాధు తేన యత్ కృతం తత్ బ్రహ్మ ప్రమాదాది దూషితం భవితుమర్హతి. పరంతు
శంకరః శంకర సాక్షాత్ ఇత్యుక్త్వాత్ సాక్షాత్ పరమేశ్వర అవతార భూతః ఇది కృత్వా భ్రమ ప్రమాదాది దూషిత పుంవిశేషః సహనం భవతి ఇది కృత్వా ప్రామాణికత్వ ప్రయోజనం అత్ర వర్తతే తత్ర న వర్తతే ఇది ఆదౌ కథే దెన్ ద క్వశ్చన్ కెన్ బి రామానుజియాస్ కెన్ సే శంకరోపి ప్రాచీన అగ్రే గమిష్యతి ఫస్ట్ లెవెల్ యు కెన్ సే శంకర ఈ సాక్షాత్ అవతార పరమేశ్వర అనేవో పార్ట్ శేషాంశత్వేన జీవం పాయింట్ ఇస్ యూ కోటెడ్ సమ్ స్మృతి ఐ యామ్ సారీ యూ కోటెడ్ సమ్ స్మృతి ఐ యామ్ కోటెడ్ సమ్ అదర్ స్మృతి బేస్డ్ ఆన్ ది స్మృతి కోటెడ్ బై యూ ఐ యామ్ ట్రైయింగ్ టు డిఫెండ్ మై కేస్ So you said, so Panipatihi, Panipatihi is anyway only Shesha of Vishnu and therefore he is Shesha Avatara, he is Purna Avatara, therefore I say, suppose you say, then he says, Shesha of the Eva Traya Sampratipanna, Sampratipanna means accepted with both schools. That is Shantaropi Asyam Sahai Vipraya Vuchidhes, Sayeva Nivaitis today, then he may say, Lord, even Advaita, you say Brahman, तदेव अपरिच्छिन्नं वस्तु तत्र शंकरो वा भवतु विष्णुर् वा भवतु ब्रह्मा वा भवतु तेन उपाधिमन्तः एव अतः तदंशभूताः एव तथा अत्र अंशत्वं तथा तत्र अंशत्वं भवत्येव इति कृत्वा तेन भवता उपस्थापयितुं न शक्यते सः ब्रह्मप्रमाणादि दूषितः न भवति ब्रह्मविष्णुतादीनां त्रयाणां एके So he is saying, this argument is not acceptable. Ekameva tvadi vedad evam vartate iti kritva tadeva ekat na tu yathava bhavatam amshah iti angikrita tatha amshatvena vayam angikurma tasyai upadhi vedad veda iti kritva ayam parameshwara eva iti evam vyavasthapayanti పరమేశ్వర తత్వాత్ బ్రహ్మ ప్రమాణోజితత్వం నభవితమవతి ఇది ఏది ఏదేవ ఉపాధే ఇది ఆదుః అంటే ఇఫ్ యు వాంట్ టు గో ఫర్దర్ ది ఆర్గ్యుమెంట్ కెన్ గో లైక్ దిస్ నౌ సీ లెట్ us ఆఫ్టర్ ఆల్ టిల్ నౌ సహ అవతార భూతః ఇత్తం ఇదాని కేన ఇదాని నిశ్చయః కృతః భవతా స్మృతివాక్యం ఉదాహరణం మయా అన్య స్మృతివాక్యం ఉదాహరణం స్మృతికర్తారేవ హేతు జీవభూత అతః అనేన యః ఉపాత్తః స్మృతిః స్వస్మృతిరేవ బ్రహ్మ ప్రమాద దృష్టం అతః కథం నిశ్చయః ఇది ఇదానీ శంకా శ్రుతికర్తారస్య శ్రుతికర్తార స్మృత్యా ఇదానీ నిశ్చయ కృతః బ్రహ్మప్రమాదాది దూషిత భూమి విశేష అకర్తృత్వం ఇది ఏవ తత్ర ప్రామాణికత్వ ప్రయోజకం బోధాలు ఇదానీ ఉభయమపి స్మృతి స్మృతికర్తా కృతం ఇది కృత్వా అత్రైవ దోషం భవితుం వర్హతి ఇది మూలతో ఇదానీ తత్ర ఉచ్యతే నందేవ జీవవాక్యానాం అగ్రాహ్యత్వే భవతా కిం ప్రతిపాదితం ఎరుకు జీవకృతం అతః ఎత్తు న ఉపాధే తద్ ఈశ్వరకృతం ఎరు వాక్యద్వయమపి జీవకృతమేవ ఇది తత్ర ఉచ్యతే ఓ గాక్యత్వే స్త్రేహ ప్రమాణం నస్సు భూమి చేదు ఇవం
स्मृतिरत्नानाञ्जीनत्वेऽपि स्मृतीनां व्यरवर्तेन प्रामाण्या तत्र उच्यते न हि स्वतः प्रमाणं स्मृतयः एतस्तु ब्रह्मप्रमादादि दुर्दोष अग्रस्तत्वेन स्वतः प्रमाणम् एवं भगवतः श्रीकृष्णादेव वाक्ये उक्तम् इति एतावत् आगतम् कथञ्चिदपि अहम् एतत् नाङ्गीकरोमि इदानीं तत्र एतत् स्मृति अविरुद्धं तच्च स्मृतिविरुद्धम् इति कथं वेदविरुद्धम् इति एषा स्मृतिः वेदविरुद्धा सा स्मृतिः वेदसङ्गता इति कथम् उभयमपि तत्र रामानुजः शेषावतारभूतः इत्यत्रापि इति एकम् अथवा एवमपि मास्तु अत्र इति संशयः प्रकारान्तरेणापि मदीयं मतं स्थापयामि कृत्वा अग्रे गतिवा वेदैकैवप्रमाणम् भगवद्गीतादिकं सर्वं तु वेदवदया अद एव भगवद्गीतादीनां एवं स्मृतिप्रामाण्यस्य श्रुतिमूलकत्वादेव प्रत्यक्षश्रुतिरोधे स्मृतिः न प्रमाणमिति विरोधाधिकरणे समाप्तम् एकम् अधिकरणं वर्तते एवम् अस्माभिः ज्ञातव्यं स्मृत्योः परस्परविरोधे सति का स्मृतिः ग्राह्या इत्युक्तौ यस्याः स्मृतेः वेदानुग्रहः वर्तते सा एव ग्राह्या इति निर्णयः वर्तते विरोधाधिकरणमिति मीमांसाशास्त्रे तत्र एवं वर्तते श्रुतेः स्मृतेश्च विरोधे सति श्रुतिरेव ग्राह्या स्मृत्योः परस्परविधे विरोधे सति या स्मृतिः तत्र श्रुत्यविरुद्धा भवति सा ग्राह्या इति तत्र निर्णयः कृतः वर्तते तदुन्नीत्या अस्मकृते उभयोः स्मृत्योः यदि वेदप्रामाण्यं स्यात् स्मृतिद्वयस्यापि तत्र तावत् अस्माभिः तत्र अन्यप्रकाराः तत्र मीमांसाशास्त्रे तत्र अस्माभिः गृह्यन्ते उभयोः प्रामाण्ये सति तत्र प्रकारान्तरेण अस्माभिः निर्णयः तत्र क्रियते वस्तुतः एतत् कदाचित् अनेन प्रकारेण भवति वेदवाक्येषु अपि एवं भवति किमुच्यते इदानीं तत्र त्वं सिंहः इत्युक्तौ एवं कश्चन प्रश्नः वक्तुम् इच्छामि गुरोः वाक्यम् अविचार्य परिपालनीयम् इति एकत्र उच्यते पुनश्च वेदे एव अस्मात् यानि शिष्टानि सन्ति आचरणानि तानि एव उपास्व इत्यपि उच्यते तर्हि अनयोः मध्ये कथं अविचार्य पालनीयं गुरोराज्ञा किन्तु तत्र पुनः स्वयं गुरुरेव उच्यते यान्यस्माकं सुचरितानि इति वदति तर्हि किं तत्र विचारकार्यः उत न इदानीं पश्यतु तत्र एवं तत्र अस्माकम् एतादृशस्थले तु उभयं प्रमाणम् इत्यपि गृह्यते एतत् पालनेन इति तत्र एतादृशस्थले महती श्रद्धा अत्र अस्ति चेत् सा श्रद्धा मां गच्छति यावता इदानीं तत्र सर्वत्र एवमेव भवति अविचार्य न करणीयम् इत्युक्तौ यदि भक्त्युद्रेकः स्यात् तर्हि तत्र विचारः नैव भवति तावती श्रद्धा अस्ति चेत् यदि श्रद्धायां तत्र वैकल्यं स्यात् ज्ञायते यदि तावती श्रद्धा स्यात् तर्हि श्रद्धा इमम् उद्धरति इत्येव तत्र दृष्टान्तैः भवद्भिः अस्माभिः प्रवचयितुं शक्यते तत्र परशुरामेण कृतम् इत्यत्र तत्र विचारः न कृतः तेन हानिरपि न सञ्जाता तत्र श्रद्धायाः उद्रेकः यदि स्यात् श्रद्धत्स्वसौम्या इत्युक्ते यदि तथा न स्यात् तर्हि सङ्कटे वस्तुतः एतदुदाहरणेन तत्र
त्यज्यते टीकायां तैत्रीयोपनिषदः टीकायां परशुरामस्य विषयमेव उत्थाप्य एवं न कार्यमिति उक्तम् तन्नाम यान्यस्माकं सुचरितानि नो इतराणि इत्यस्य एतदेव उदाहरणत्वेन दत्तम् तत्र इदानीं तत् अनन्तरम् अहं विचारयामि इदानीं समापयामि इदानीं समापयामि यत् अनन्तरं विचारयामि इदानीम् अत्र पश्यतु अत्र किम् उक्तं तत्र एवं विरोधे सति एतत् ग्राह्यम् अत्र च किं जातम् इत्युक्तौ तत्र विशिष्य रामानुजशङ्करभाष्ययोर्मध्ये रामानुजशङ्करभाष्ययोर्मध्ये तत्र एकत्वं यदि श्रुत्या प्रतिपादितम् अद्वितीयत्वं यदि श्रुत्या कठोरेण उक्तं तस्य विरोधः भवति इति कृत्वा एतदेव ग्राह्यं तदनुकूलतया इदानीं श्रुतिविरुद्धतया एतैः अर्थः प्रतिपादितः इति कृत्वा साक्षात् श्रुतिविरोधः वर्तते इति कृत्वा एतत्त्वम् अप्रमाणम् इति व्यवस्थाप्य संस्कृतो गत्वा कथयति वृत्तिकारमतस्य उपनिषद्विरुद्धार्थप्रतिपादनत्वेन क्रियते इति प्रतिज्ञाप्रियते प्रदर्श्यते इति उपोद्घातरूपेण यतैः आदौ रचितः कथं यतैः अन्यविषयाः प्रतिपाद्यन्ते इति अग्रिमे प्रवचने भविष्यति एतावता इदानीं यदि अत्र छात्राणाम् इच्छा किमपि स्यात् तर्हि वेदान्तविषयम् अधिकतया न जानन्ति किन्तु बोद्धुं शक्नुवन्ति प्रकाशने एव तैः कश्चन क्लेशः अत्र श्रवणवर्णादिविषये पूर्वानुचाः सिद्धान्ते कुत्रत्य टीकायां बालगोपालेन्द्र एकत्र एवं भवितुमर्हति परन्तु तत्र विचार्यमाणे अहं कथयिष्यामि केवलं जिज्ञासे आङ्ग्लभाषायां न संभवति इति या प्रतीतिः सा असम्भावना संस्थापयति परिच्छिन्नस्य आत्मनः अपरिच्छिन्नेन ब्रह्मणा यत् सामानाधिकरण्यं तत् नैव आनन्दसुरगा वस्तु वर्ण्यते आनन्दरूपं वर्ण्यते कथम् अनयोः सामानाधिकरण्यं तत् इदानीं त्वया यः आत्मत्वेन प्रतीतः परिच्छिन्नं वस्तु तत् वस्तुतः अपरिच्छिन्नमेव इदं
शरीरं स्वीकृत्य त्वया आत्मत्वेन गृहीत्वा त्वया असंभावना अनुभूयते। परन्तु यत् अवच्छेदरहितं वस्तु अत्र अभिस्यूतं भाति तदेव अस्माभिः आत्मसंवेद उच्यते इति तत्र युक्त्या शरीरावच्छिन्नः यः पदार्थः सः आत्मपदार्थो न भवति इति युक्त्या विवेकः तदनन्तरम् अनेन उपसामानार्थे इति मननेन एतदेव आदौ मामत्यां निष्कर्षः भवति। यदा भवति तदा मननेन असम्भा श्रुत्युक्तस्य श्रुत्युक्तस्य अर्थस्य असंभावनाया भात सा युक्त्या जगति असंभावनाया युक्ति मनने जातायाम अपि तत्तु कदा भवति तो उद्दिष्टासने नैव आगच्छति विपरीत भावना आदिमा भक्तिः अस्माकं मध्यासभाष्ये मिथ्येति भवितुं युक्तम् इति कथयति खलु। मिथ्येति भवितुं युक्तम् इत्युक्ते युक्त्या पर्यालोच्यमाने एवमेव भवति मिथ्या इति अथापि नैसर्गिकोऽयं लोकव्यवहारः इति वर्तते खलु। तत्र नैसर्गिकोऽयं लोकव्यवहारः इति तत् केवलं युक्त्या पर्यालोच्यं केवलं तात्पर्यग्रहणं भवितुमर्हति। युक्त्या पर्यालोचनेन आत्मब्रह्म ऐक्यं कथं कथं भवति? अपरिच्छिन्नं यद् चिद्वस्तु अत्र तत् तदेव चिद्वस्तु इति भवितुमर्हति खलु। अत्र सद्रूपं यत् केवलम् इदरत् सर्वं परित्यज्य इदरत् सर्वं परित्यज्य इदानीं घटे नष्टे अयमात्मा तदेव अयमात्मा इत्यत्र आत्मशब्देन केवलं सद्वस्तु चिद्वस्तु मात्रं दृश्यते आवश्यकं सर्वं परित्यज्य तदानीं तु भवति। इदानीं युक्त्या एतत् यत् तदेव एतद् यत् सत् तदेव इदानीं तद्यत् सत् तदेव अत्र भावते अस्मात् चिद्रूपाद् एतद् अनन्यम् इत्यपि ज्ञायते परन्तु अनुभवे यत् भवति तत्र विपरीतवासनया भवितुं युक्तं हि शेष युक्त्या पर्यालोच्यमाने मिथ्यैव परन्तु एवं निरुध्यासनं नाम परन्तु तत् यावता संशयः भवति श्रुत्युक्तार्थे एव संशयः यावता भवति तावता निरुध्यासनं न भवितुम् युक्त्या तस्य निराकरणे कृते श्रुत्युक्तार्थः सङ्गच्छते इति तु प्रथमतः अस्माभिः निश्चेतव्यं तदनु तदनु दिस् इस् अ प्रोसेस् बट् इट् इस् नाट् इमेजिनेशन् See, this has to come into practice. For it to come into practice, you have to do a certain process. This process is basically... Tomorrow, we discuss the Vastu Tantra and Purusha Tantra. The Dhanam Nama, Dhana and Dhyana. Okay. That's why very important. Yeah. This is, Bhavana is also kind of a Purusha Tantra. We imagine in that time. So, this is something which you understand as real. Real. This is truth. But this truth is not something which is experienced by me. For that, I have to undergo a certain process, and this process is a conviction. No. See, you already get this conviction. But this conviction has to come into practice. Exactly. This conviction comes into practice by a certain process. We gave various examples of this Vyasa Putra, this Putra. What is that? So, this is something which has to evolve over a certain period of time. So,
Viparita Bhavana Vivarti is Yuktya, I can see this. But there are certain vasanas which are prohibiting me. That the vasanas we go by this vasana. This has to crash that out. Swamiji says, Putro Dhrukantu Hridime Raja Bhati Kinchit Tasmat Pamem Sharanam. So Sharanayati, you try to get to that. That is... It will come to practice. There is another way of seeking grace. I need a grace so that this by which this word vasana gets so that it becomes ideal completely. And that actually is this vasana has to be satsambhati. There's one samadhanam as one of the preliminary qualifications. But that's also samadhi. No, that is seen. Samadhi is according to yoga sadhus, that's the final. Samadhanam is one level, you can just say this ekabhasha. Samadhanam in this, samadhanam generally, when you say, samadhanam is a certain state in which your mind does not engage. This is samadhanam, so it is primarily from this. So there is no question of doubt. So it has reached a certain state. Agnan, samadhanam putting it there. So it is not getting moved by various other bhavanas. Viveka Chodamanam tu atyantika samadhi reva uchyate. Tattu tatra adhikarasya lakshana, adhikarinaha lakshanatvena tu tatra na sangachyate eva bhati. Apatataha tata bhati. But this is a preliminary qualification. Tatra sa vadati, sarvada sthapanam buddhehe shuddhe brahmani sarvada. Etat samadhanam ityuktam atyantasya lalanam. Eti sadhaneva brahmani samadhanam syat. एतद्वा अस्मभिः ग्राह्यं तद्वा ग्राह्यं इति बहुधा एवं भवति मया यत्क्रियते तत् समीचीनं न वा एतद् मोक्षप्रतिषेधि न वा मया यत्क्रियते मध्ये गत्वा ग्रामः किं भवति इति एतादृश संशयादिः एव तत्र वारणम् इति तस्य निवृत्तिः इति सामान्यतः समाधानम् सर्वे अथ शब्दार्थ विचारः अग्रे ओर्णमिगच्छते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरे ॐ तत्सत् श्रीराम कृष्णार्पणम्.